ी काञ्चीनगरनिलये त्वत्करुणया समृद्धा वाग्धाटी परिहसतमध्वी कवयताम् उपादत्ते मारप्रतिभट जटा जुटा मुकुटी कुटिरोल्लासिन्याः शतमखतटिन्या जयपटीम् पुरस्था कामाक्षी प्रचुरसमाखण्डलपुरी पुरन्ध्रीणां लास्यं तव सनकैहि नखश्रीभिः स्मेरा बहुवितनुते नूपुरवैः चमत्कृत्य शङ्के चरणयुगली चाटुरचनाः सरोजं निदन्ति नखकिरणकर्पूरशिशिर निषिक्ता मारेर्मुकुटशशिरेखाहिमजलैः स्फुरन्ती कामाक्षी स्फुटरुचिमये पल्लवचये तवा दत्ते मैत्रीं पदकसुदृश पादयुगली नतानां सम्पत्तेरनवरतमाकर्षणजपः प्ररोहत्संसारप्रसरगरिमस्तम्भनजपः तदीयः कामाक्षी स्मरहरमनो मोहनजपः पटीयान्नः पायात्पदनलिनमञ्जीरनिनदः वितन्वीधानाधे मम शिरसि कामाक्षी कृपया पदाम्भोजन्यासं पशुपरिभृडप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृश्यानानद्यन्ते नलिनभवनारायणमुखाः प्रणमोद्याद्बृन्दारमुकुटमन्दारकलिका प्रकरममय धूम प्रचुरिमा प्रदीप्तः पादाब्जच्युतिवितति पाटल्यलहरी कृशानुः कामाक्षा संसार मदहतु संसारविपिनम् वलक्षस्रीवृक्षाधिपसिषु सदृक्षैस्तैव नखैः क्षणान्मे कामाक्षी क्षपितभव संक्षोभगरिमा वचो वै चक्षण्यं चरणयुगलीपक्ष्मलयतात् समान्तात् कामाक्षी क्षचितमिरसन्तानसुभगान् अनन्ताभिर्भाभिर्दिनमनुदिगन्तान् विरचयन् अहन्ताया मम जडिमदन्तावलहरिः विभिन्तां सन्तापं तव चरणचिन्तामणिरसौ दधानो भास अमृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतो मन्दो गङ्गाधरमहिषी कामाक्षी भजतां तमःकेतुर्मातस्तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुक्षा न सुलभा प्रधानाद्दीनानाममरुतरुदौर्भाग्यजननीं जगज्जन्मक्षेमक्षयविदिषु कामाक्षि पदयो दुरीणामिष्टे करस्तव वणितुमाहो पुरुषिकाम्